ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। स्वतः सिद्धं शुद्धस्फटिकमणिभूभृत्प्रतिभटम् सुदासद्रीचीभिर्द्युतिभिरवदातत्रिभुवनम् अनन्तैस्त्रय्यन्तैरनुविहितहेषाहलहलम् हताशेषावद्यं हयवदनमीडीमहिमहः। समाहारः साम्नां प्रतिपदमृचां धामयजुषा लयः प्रत्यूहानां लहरिविदतिर्बोधजलदेः। कथा।